नमः सर्वेभ्यः व्योम संस्कृत पाठशालायाः लघु सिद्धांत कौमुदी द्वितीय भागे चतुर्थाध्यायस्य अष्टमः पाठः अद्य वयं उकारान्त पुल्लिंगेषु क्रोष्टु शब्दस्य रूपाणि यानि अवशिष्टानि तानि कथं सिद्ध्यन्ति इति पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अस्माभिः उकारान्तेषु शम्भुशब्दः हरिवद् भवति इति ज्ञातम्। क्रोष्टु इति विशिष्टः शब्दः यत्र असंबुद्धौ सर्वनामस्थाने त्रिज्वद् भावः विधीयते त्रिज्वत् क्रोष्टुः इति सूत्रेण। अतः संबुद्धिं विहाय अन्येषु सर्वनामस्थानप्रत्ययेषु त्रिज्वद् भावः भवति। त्रिज्वद् भावः इत्युक्ते उकारान्तः क्रोष्टुशब्दः ऋकारान्तः भवति क्रोष्टृ इति। त्रिजन्तानां यद्यत् कार्यं विहितं तत्सर्वम् अस्य शब्दस्यापि भवति। तेन ऋदुशनस्पृदं सोनेहसाञ्च इति सूत्रेण अनङ् आदेशः, अप्तृन्तृच् इत्यादिना सूत्रेण उपधादीर्घः, क्रोष्टान् स् हल्ज्ञादिना सुलोपे नलोपः प्रातिपदिकान्तस्य इति नलोपे क्रोष्टा इति रूपं सिद्ध्यति। द्विवचने क्रोष्टु औ त्रिज्वद्भावः ततः ऋतो नि सर्वनामस्थानयोः इत्यनेन गुणः भवति। तदा स च गुणः उरण्परः इत्यनेन रपरः क्रोष्टर् औ अप्तृन्तृच् इति उपधादीर्घे क्रोष्टारौ एवमेव क्रोष्टारः इति। सम्बुद्धौ त्रिज्वद्भावः नास्ति। ह्रस्वस्य गुणः इति उकारस्य गुणः ओकारः, एङ्ह्रस्वात् सम्बुद्धेः इत्यनेन सकारस्य लोपः, हे क्रोष्टो हे क्रोष्टारौ हे क्रोष्टारः। क्रोष्टारं क्रोष्टारौ इति समानं। शस् प्रत्यये पुनः त्रिज्वद्भावः नास्ति। क्रोष्टु अस् प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घे, तस्माच्च सोनः पुंसि इति सकारस्य नकारादेशः, क्रोष्टून् इति रूपं भवति। तृतीयातः किं भवति इति अग्रे द्रष्टव्यम्। तत्र अग्रिमं सूत्रमस्ति विभाषा तृतीयादिष्वचि इति, सप्तमाध्याये प्रथमपादे सप्तनवतितमम् इदम्। विभाषा तृतीयादिषु अचि इति छेदः। क्रोष्टुः त्रिज्वत् इति पूर्वतनसूत्रात् अनुवर्तते। तृतीयादिषु अचि, तृतीयाविभक्तेरारभ्य अजादिप्रत्यये परे क्रोष्टुशब्दः विभाषा विकल्पेन त्रिज्वद्भवति इति सूत्रार्थः। अजादिषु तृतीयादिषु क्रोष्टुः वा त्रिज्वत्। इदमपि अतिदेशसूत्रं, त्रिज्वद्भावस्य अतिदेशः क्रियते तृतीयादिषु अजादिषु विभक्तिष्वेव। तेन किं भवति? क्रोष्टु टा प्रत्ययः, तत्र विभाषा तृतीयादिष्वचि इति त्रिज्वद्भावे कृते क्रोष्टृ आ, इकोयणचि इत्यनेन यणादेशे कृते क्रोष्ट्रा इति एकं रूपं। त्रिज्वद्भावः विकल्पेन, अतः तस्य अभावे, त्रिज्वद्भावः नास्ति चेत् आङोनास्त्रियाम् इत्यनेन नाभावः क्रियते, क्रोष्टु ना इति अपरं रूपं भवति। एवमेव चतुर्थ्यां त्रिज्वद्भावे कृते यणादेशे क्रोष्ट्रे इति रूपं, तस्य अभावे घिसंज्ञा अस्ति क्रोष्टु इत्यस्य, घेर्ङिति इत्यनेन गुणे क्रोष्टो ए, एचोयवायावः इति अवादेशे क्रोष्टवे, क्रोष्ट्रे क्रोष्टवे इति रूपद्वयम्। पञ्चमी विभक्तौ ऋत उत् इति एकं सूत्रं प्रवर्तते, षष्ठाध्याये प्रथमपादे शतोत्तरम् एकादशम् इदं सूत्रं। ऋतः नसिंहसोरति
उत एकादेशः इति सूत्रार्थः ऋतः इति पंचमी उत इति प्रथमा ngasi ngasoho इति षष्ठी अति इति सप्तमी पूर्वपरयोः एकः इत्यधिकारः एकादेशाधिकारे इदं सूत्रं विधीयते ऋतः ngasi ngaso rati ऋकारः अस्ति ngasi ngas प्रत्यययोः ह्रस्व अकारः उभयोः स्थाने उत उकारः एकादेशः अनेन सूत्रेण विधीयते उकारादेश विधायकं इदं सूत्रं पितृ अस् इत्यस्ति पित ऋकारः अग्रे ngasi प्रत्ययस्य ngas प्रत्ययस्य वा अकारः ऋकार अकारयो स्थाने उकारः एकादेशः स च अण्वर्णः अ इ उ ऋकारस्य स्थाने यदा अण्वर्णः विधीयते उरण्रपरः इत्यनेन रपरः सन्नेव प्रवर्तते अतः उर् इति आदेशः पितृ अस् इत्यत्र पित उर् स् ऋकारस्य अकारस्य रपरः उकारः आदेशः पितुर् स् इति भवति एवमेव इदानीम् अस्माकं क्रोष्टुशब्दः त्रिज्वद्भावे कृते क्रोष्टृ अस् अधुना अत्र ऋत उत इत्यनेन उकारादेशे कृते क्रोष्टुर् स् इत्यस्ति अत्र संयोगान्तस्य लोपः इत्यनेन संयोगान्तं यत् पदं क्रोष्टुर् स् इति सुबन्तत्वात् पदसंज्ञकमस्ति पदस्य अन्ते रेफसकारसंयोगः संयोगान्तस्य लोपः इत्यनेन सकारलोपः प्राप्नोति तत्र एकं नियमसूत्रमस्ति रात् सस्य संयोगान्तस्य लोपः इत्यस्य अग्रिमम् इदं सूत्रं रात् इति पञ्चमी सस्य इति षष्ठी इदं नियमसूत्रं कस्य नियमः संयोगान्तलोपस्य नियमः अनेन सूत्रेण क्रियते कः नियमः सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति इति नियमलक्षणं पूर्वतनसूत्रेणैव संयोगान्तस्य लोपः इत्यनेन संयोगः अस्ति चेत् अन्तिमवर्णस्य लोपः सिद्ध्यति किन्तु अनेन किमुच्यते रेफात् परस्य सकारस्य लोपः भवति अर्थात् रेफात् परः अन्यः कोऽपि वर्णः अस्ति चेत् संयोगः संयोगे प्रथमः वर्णः रेफः द्वितीयः वर्णः सकारश्चेत् लोपः भवति अन्येषां वर्णानां लोपो न भवति इति नियमफलं रेफात् संयोगान्तस्य सस्यैव लोपः नान्यस्य वस्तुतः पितुर् स् इत्यत्र सकारलोपं साधयितुम् इदं सूत्रं नापेक्ष्यते संयोगान्तस्य लोपः इत्यनेनैव वयं सकारं लोपयितुं शक्नुमः किन्तु इदं नियमसूत्रम् अस्ति इत्यतः किं भवति अन्यत्र रेफस्य अन्यैर्वर्णैस्संयोगः पदान्ते विद्यते चेत् लोपः न भवति ऊर्क् इत्यस्ति ऊर्ज् इति शब्दस्य प्रथमैकवचनान्तम् अमार्ट् इत्यस्ति मृज् धातोः सिद्धं रूपम् अत्र रेफककारसंयोगः रेफटकारसंयोगः पदान्ते अस्ति एतादृशेषु संयोगान्तस्य लोपः इति लोपः न भवति नियमस्य तदेव फलं पितुर्स् इत्यत्र भवति इति फलं न तत्तु सिद्धमस्ति सिद्धे सति आरभ्यमाणः विधिः अत्रैव भवति अन्यत्र न भवति इति बोधयितुं प्रवृत्तमस्ति अतः रात्सस्य इत्यनेन रेफात् परस्य संयोगान्तसकारस्य लोपः भवति अन्येषां वर्णानां लोपो न भवति इदानीं रेफात् संयोगान्तस्य सस्यैव लोपः नान्यस्य रस्य विसर्गः क्रोष्टुः इति रूपं क्रोष्टुशब्दः त्रिज्वद्भावः ऋत उत इति उकारः क्रोष्टुर् स्
रात्सस्य इत्यनेन रेफात् परस्य सकारस्य लोपः विद्यमानः रेफः पदान्ते अस्ति अतः खरवसानयोर् विसर्जनीयः इत्यनेन विसर्गे कृते क्रोष्टुः इति रूपं भवति इदं तु त्रिज्वद्भावपक्षे त्रिज्वद्भावः नास्ति चेत् तदा घेर्ङिति इत्यनेन उकारस्य गुणः ओकारः क्रोष्टो अस् नसिंहसोश्च इत्यनेन पूर्वरूपं भवति क्रोष्टोस् ततः ऋत्वे विसर्गे कृते क्रोष्टोः इति रूपं सिद्ध्यति अग्रे क्रोष्ट्रोः क्रोष्ट्रोः इति ओस् प्रत्यये रूपं त्रिज्वद्भावः इकोविणचि इति यण् ऋत्वे विसर्गे क्रोष्ट्रोः इति रूपं त्रिज्वद्भावः नास्ति चेत् साक्षात् यणादेशः क्रियते क्रोष्ट्वोस् ऋत्वे विसर्गे क्रोष्ट्वोः इति रूपम् अधुना आम् प्रत्ययः क्रोष्टुशब्दात् आम् प्रत्ययः अत्र किं करणीयम् इति प्रश्नः विभाषातृतीयादिष्वचि इत्यनेन त्रिज्वद्भावः करणीयो वा ह्रस्वनद्यापोनुट् इत्यनेन नुडागमः करणीयो वा इति प्रश्नः किमर्थम् इति चेत् अत्र विप्रतिषेधः अस्ति त्रिज्वद्भावः क्रोष्ट्रा क्रोष्ट्रे इत्यादिषु स्वातन्त्र्येण प्रवर्तते तत्र ह्रस्वनद्यापोनुट् इत्यस्य प्रवृत्तिः नास्ति नुडागमस्य अवकाशः तु रामाणां हरीणां शम्भूणाम् अन्यः कोऽपि शब्दः अस्ति चेत् तत्र त्रिज्वद्भावस्य प्रसक्तिः नास्ति एवञ्च तुल्यबलयुक्तं सूत्रद्वयं तयोः विरोधः विप्रतिषेधः विप्रतिषेधे परं कार्यम् इति स्वीकुर्मः चेत् अत्र वस्तुतः त्रिज्वद्भावः एव भवेत् किन्तु अत्र विशिष्टं वार्तिकमस्ति नुमचिरत्रिज्वद्भावेभ्यः नुट् पूर्वविप्रतिषेधेन नुम् अचिरत्रिज्वद्भावेभ्यः एतेभ्यः त्रिभ्यः कार्येभ्यः नुडागमः प्रवर्तते नुट् भवति किमर्थं पूर्वविप्रतिषेधेन इति वार्तिकमस्ति पूर्वविप्रतिषेधः इत्युक्ते किं सामान्यतः वयं जानीमः विप्रतिषेधे परं कार्यं भवति किन्तु प्रयोगम् आश्रित्य कानिचन स्थलानि तादृशानि सन्ति यत्र पूर्वतनसूत्रस्यैव प्रवृत्तिः भवति परसूत्रस्य प्रवृत्तिः न भवति तत्र प्रयोगः एव प्रमाणं तादृशः एव प्रयोगः भाषायां दृश्यते इति अतः विप्रतिषेधे पूर्वसूत्रस्य बलवत्त्वं यत्र उच्यते सः पूर्वविप्रतिषेधः इत्युच्यते वार्तिककारेण तत्र तत्र निर्देशः क्रियते कुत्र पूर्वविप्रतिषेधः भवति इति अत्र नुडागमः भवति त्रीणि कार्याणि सन्ति तेभ्यः नुडागमः पूर्वम् उक्तश्चेदपि बलवद् भवति अतः नुडागम एव भवति इति कानि तानि त्रीणि इति चेत् नुम् अस्ति इकोचिविभक्तौ इत्यनेन नुमागमः नपुंसकलिङ्गे अस्माभिः दृश्यते अतः सः सप्तमाध्याये अस्ति तदपेक्षया नुडागमः पूर्वः स एव भवति अचिर इति अचिर ऋतः इति सूत्रमस्ति सोऽपि सप्तमाध्याये तिसृ चतसृ इति शब्दयोः अस्य प्रवृत्तिः भवति तदपेक्षया नुडागमः पूर्वविप्रतिषेधेन भवति त्रिज्वद्भावः तु अधुना दृष्टः विभाषातृतीयादिष्वचि इति एतेभ्यः त्रिभ्यः यदा विप्रतिषेधः भवति नुडागमस्य यद्यपि परत्वात् तेषां प्रवृत्तिः स्यात् इति चिन्त्यते तत्र पूर्वविप्रतिषेधेन नुडागमः एव प्रवर्तते वार्तिकबलात् तेन किं भवति अत्र एकमेव रूपं भवति यदि
त्रिज्वद्भावः क्रियते तर्हि रूपद्वयं सिद्ध्यति एकं क्रोष्टृणामिति अपरं क्रोष्टूनामिति प्रयोगे तु तादृशं नास्ति इत्यतः पूर्वविप्रतिषेधेन आदौ नुडागमः एव क्रियते क्रोष्टु नाम इति नुडागमे कृते अजादिविभक्तिः नास्ति इत्यतः त्रिज्वद्भावस्य प्रसक्तिः नास्ति क्रोष्टु नाम नामी इत्यनेन दीर्घे क्रोष्टूनाम् इति एकमेव रूपं साधु सप्तम्येकवचने नीप्रत्ययः अत्र त्रिज्वद्भावः भवति क्रोष्टृ इ ऋतो नी सर्वनामस्थानयोः नीप्रत्यये परेपि गुणः विहितः रपरः अतः क्रोष्टरि इति एकं रूपं तदभावे अच्चघेः इत्यनेन अंगस्य अकारादेशः प्रत्ययस्य उकारः क्रोष्ट औ वृद्धिरेचि इति वृद्धौ क्रोष्टौ क्रोष्टरि क्रोष्टौ इति रूपद्वयम् पक्षे हलादौ च शम्भुवत् क्रोष्टु शब्दस्य विशेषः त्रिज्वद्भावः सः सर्वनामस्थाने नित्यं भवति अतः एकमेव रूपं सिद्ध्यति क्रोष्टा क्रोष्टारौ क्रोष्टारः क्रोष्टारं क्रोष्टारौ इति धातृशब्दवद् रूपाणि भवन्ति तृतीयाविभक्तेरारभ्य अजादिप्रत्यये परे विकल्पेन त्रिज्वद्भावः भवति अतः धातृशब्दवदेकं रूपं शम्भुशब्दवद् अपरं रूपं तदेव पक्षे शम्भुवत् इत्युच्यते अतः क्रोष्ट्रा क्रोष्टुना क्रोष्ट्रे क्रोष्टवे क्रोष्टुः क्रोष्टोः क्रोष्ट्रोः क्रोष्टवोः क्रोष्टरि क्रोष्टौ इति रूपद्वयम् एतेषु पञ्चसु प्रत्ययेषु भवति सम्बुद्धौ त्रिज्वद्भावः नास्ति शस् प्रत्यये त्रिज्वद्भावः नास्ति आम् प्रत्यये नुडागमः विप्रतिषेधेन भवति अतः त्रिज्वद्भावः नास्ति तृतीयातः आरभ्य हलादिविभक्तौ त्रिज्वद्भावः नास्ति एतेषु सर्वेषु प्रत्ययेषु शम्भुवत् एकमेव रूपं भवति हे क्रोष्टो क्रोष्टून् क्रोष्टुभ्यां क्रोष्टुभिः क्रोष्टुभ्यः क्रोष्टूनां क्रोष्टुषु इति अयं क्रोष्टुशब्दः आदौ सर्वनामस्थाने नित्यं त्रिज्वद्भावः तेन सुप्रत्यये किं भवति ऋदुशनस्पुरदं सोनेहसाञ्च इति अनं अप्तृन्तृच् इति उपधादीर्घः अन्येषु सर्वनामस्थानेषु ऋतोङि सर्वनामस्थानयोः इति गुणः अप्तृन्तृच् इति उपधादीर्घः तृतीयातः अजादिप्रत्यये परे विकल्पेन त्रिज्वद्भावः तत्र त्रिज्वद्भावे कृते ताङे ओस् इति त्रिषु इकोयणचि इति यण् भवति क्रोष्टृ आ क्रोष्ट्रा क्रोष्टृ ए क्रोष्ट्रे क्रोष्टृ ओस् क्रोष्ट्रोस् ङसि ङस् प्रत्यये ऋत उत् इत्यनेन उकारः एकादेशः भवति क्रोष्टुर् स् रात्सस्य इति सलोपे रेफस्य विसर्गे क्रोष्टुः इति रूपम् ङीप्रत्यये पुनः ऋतोङि सर्वनामस्थानयोः इति गुणः रपरः क्रोष्टरि इति भवति अन्यत्र शम्भुवद्रूपाणि तु ज्ञायन्त एव यत्र यत्र त्रिज्वद्भावः नास्ति तत्र शम्भुवद्रूपाणि भवन्ति मूलं पठामः विभाषा तृतीयादिष्वचि अजादिषु तृतीयादिषु क्रोष्टुर्वा त्रिज्वत् क्रोष्ट्रा क्रोष्ट्रे ऋत उत् ऋतः ङसिङसोरति उत् एकादेशः रपरः रात् सस्य रेफात् संयोगान्तस्य सस्यैव लोपः नान्यस्य रस्य विसर्गः क्रोष्टुः क्रोष्टुः क्रोष्ट्रोः क्रोष्ट्रोः नुमचिरतृज्वद्भावेभ्यो नुट् पूर्वविप्रतिषेधेन क्रोष्टूनां क्रोष्टरि पक्षे हलादौ च शम्भुवत्
अनेन उकारांत पुल्लिंग शब्दाः अस्माभिः अधीताः। अग्रे ऊकारांत पुल्लिंग शब्दानां रूपाणि कथं भवन्ति इति पश्यामः। येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम्।